नमो नमः सर्वेभ्यः श्रोतृजनेभ्यः विद्वद्भ्यः बान्धवाः विगते पाठे कथन्ताः धातवः व्याख्याताः तेषां रूपाणि निगदितानि। अद्य तदग्रे ग्रन्थारम्भः क्रियते। तत्र ग्रन्थः अस्ति अथ अष्टात्रिंशत् तवर्गीयान्ताः परस्मैपदिनः। एतद्धातुम् आरभ्य कथ धातु पर्यन्तं षट्त्रिंशत् धातवः अनुदात्तेतः आत्मनेपदिनः उक्ताः। अग्रे ये धातवः आयान्ति ते सर्वे परस्मैपदिनः सन्ति। अष्टात्रिंशत् संख्याकाः ते सर्वे तवर्गीयान्ताः सन्ति। तकार दकारात् दकारात् तकारान्ताः दकारान्ताः दकारान्ताः नकारान्ताः। एते धातवः न अनुदात्तेतः सन्ति, न स्वरितेतः सन्ति, न ङितः सन्ति, न ङितः सन्ति। अतः आत्मनेपद निमित्तहीनाः उभयपद निमित्तविहीनाः सन्ति। अतएव एतेभ्यः धातुभ्यो विहितानां लकाराणां स्थाने शेषात् कर्तरि परस्मैपदम् इति सूत्रेण परस्मैपद संज्ञकाः तिवादयः आदेशनवकाः भवन्ति। तत्र प्रथमो धातुः वर्तते अत सातत्यगमने। अत इत्यत्र अन्तः अकारः उदात्तः इत्संज्ञकः, अतः अयं धातुः उदात्तेत वर्तते। सातत्य गमनम नाम नैरन्तर्येण गमनम, अविच्छिन्नतया निरन्तरतया यद् गमनम तद् सातत्य गमनम। तस्मिन्नेव अर्थे अयं धातुः वर्तते। परस्मैपदी अस्ति। अतः अस्य धातोः लटि भूधातुवत् रूपाणि भवन्ति। अतः धातोः वर्तमान कालिक क्रियावृत्तेः कर्तरि अर्थे वर्तमाने लट् इति लटि लकारे लटः स्थाने परस्मैपद संज्ञकेषु तिवादिषु आदेशेषु कृतेषु तेषां तिवादीनां सार्वधातुकत्वात् तिंशित् सार्वधातुकम् इति सूत्रेण तिङ्त्वात् सार्वधातुक संज्ञा वर्तते। अतः कर्तृर्थके सार्वधातुके परे धातुः शप् विकरणो भवति कर्तरि शप् इति सूत्रेण। अतः तिवादौ परतः शपि विकरणे अनुबंध लोपे तत्र अकारः अवशिष्यते। अत् अ प्रथम पुरुष एकवचने, ति अत् अति सम्मेलने अतति एवं द्विवचने तसि अततः बहुवचने झौ झेह झकारस्य झोन्तः इति अन्तादेशे अत अन्ति। अत इत्यत्र यः शपः अकारः तस्मात् परः यः अन्तेः अकारः तस्मिन् अकारे गुणे परतः उभयोः अकारयोः स्थाने पररूपम् अकारः एकादेशो भवति। तदा रूपं सिद्ध्यति अतन्ति। मध्यम पुरुषैक वचने सिपि अतसि, द्विवचने थसि अतथः, बहुवचने थे अतथ, उत्तम पुरुषैक वचने मिपि अत मि। अत इत्यत्र अंगस्य यः अकारः अन्त्यः अकारः तस्य अकारस्य दीर्घो भवति। अतो दीर्घो यञि यञादिः प्रत्ययः अस्ति। मिप भस मस एतेषु त्रिष्वपि परतः
अंगस्य अन्त्यः यः अकारः अत इत्यस्य अकारः तस्य दीर्घो भवति आकारः। तथा च उत्तम पुरुषे त्रिषु वचनेषु रूपाणि भवन्ति अतामि अतावः अतामः। एवञ्च अस्य धातोः लटि रूपाणि इत्थं सन्ति अतति अततः अतन्ति अतसि अतथः अतथ अतामि अतावः अतामः। लिटि परोक्षानद्यतन भूतार्थ क्रियावृत्तेः धातोः परोक्षे लिट् इति लिटि लकारे कर्तरि अर्थे लिटि लकारे लिटः स्थाने प्रथम पुरुषैक वचने तिवादेशे तिपः स्थाने परस्मै पदानां णल तुषु स्थल तुषण अल्बमान् इति सूत्रेण णलि आदेशे अनुबंध लोपे तत्र अकारः अवशिष्यते। तर्हि अत अ इति रूपं जातं धातोः द्वित्वं भवति लिटि धातोरनभ्यासस्य अत इत्यस्य द्वित्वे कृते अत अत अ इति रूपं जातं पूर्वस्य अभ्यास संज्ञायां तत्र हलादिः शेषः इति हलादि शेषेण तकारः यः हल स लुप्यते अकारः अवशिष्यते। तर्हि रूपं जातं अ अत अ। अत्र अ अत अ इत्यवस्थायां द्वयोः अकारयोः प्राप्तं सवर्ण दीर्घं बाधित्वा अतो गुणे इत्यनेन पररूपं प्राप्तं तत् पररूपम् अपि अपवादत्वात् बाधित्वा अत आदेः इति उक्तेन सूत्रेण अभ्यासे यः आदिः अकारः तस्य दीर्घो भवति। यथा आस इत्यत्र उक्तम् एधामास अस अ तत्र अकारस्य दीर्घः तथैव अत्रापि अ अत अ इत्यत्र अभ्यासस्य यः अकारः तस्य अकारस्य दीर्घो भवति। दीर्घ विधायकं सूत्रं वर्तते अत आदेः अभ्यासस्य आदेः अतो दीर्घः स्यात्। अभ्यासः अस्ति अह तस्य आदिः अकारः अपि स एव व्यपदेशिवद् भावेन तस्य अकारस्य दीर्घः आकारादेशो भवति। दीर्घे कृते रूपं जातम् आ अत अ। इदानीम् आकारस्य अतस्मात् परस्य अकारस्य च उभयोः स्थाने सवर्ण दीर्घो भवति। अकः सवर्णे दीर्घः सवर्ण दीर्घे कृते रूपं जातम् आत अ सम्मेलने आत। एवं द्विवचने तसः स्थाने अतुसादेशे आततुः बहुवचने झेः स्थाने उसादेशे आतुः मध्यम पुरुषैक वचने सिपः स्थाने थली आदेशे थश्च बलादिः वर्तते किंच आर्धातुक संज्ञकः अस्ति लिट् च लिडादेशस्तिङ् आर्धधातुक संज्ञः स्यात् बलाद्यार्धातुकत्वात् थस्य इडागमो भवति आर्धधातुकस्य ढ्वलादेः इति सूत्रेण इट् टित्वात् आदिः भवति। तर्हि किं रूपं जायते आत इथ सम्मेलने आतिथ। द्विवचने थशः स्थाने अथुसादेशे आतथुः बहुवचने थस्य स्थाने अ इति आदेशे आत। उत्तम पुरुषैक वचने मिपः स्थाने णलि आदेशे अनुबंध लोपे आत। द्विवचने बहुवचने वसः स्थाने वह आदेशः मसः स्थाने मह आदेशः तयोः वलाद्यार्ध धातुकत्वात् इडागमो भवति। इडागमः टित्वात् आदिर्भवति अतः रूपं भवति आतिव आतिम। एवं च लिटि रूपाणि सन्ति आत आततुः आतुः
आतिथ आतथु आत आत आतिव आतिम। लुटि स्मरन्तु एकवारं प्रक्रियां यतो हि अयं परस्मैपदी धातुः आगतः भूधातोः अनन्तरं आत्मनेपदिनस्तु बहवः धातवः उक्ताः। अयं परस्मैपदी द्वितीयः एव धातुः वर्तते। अतः अत धातोः अनद्यतन भूते अनद्यतन भविष्यति अर्थे लुटि लकारे लुटः स्थाने परस्मैपदे तिवादेशे अत ति शपं बाधित्वा लुटि लकारे तासि ही प्रत्ययो भवति स्यतासि लृलुटोः इति सूत्रेण। किं जातम् अत तास ति तास प्रत्ययः आर्धातुकं शेषः इति सूत्रेण आर्धधातुक संज्ञको वर्तते। किंच तकारः बल अस्ति अतः बलादिरपि अस्ति बलाद्यार्धातुकत्वात् तस्य इडागमो भवति। इडागमे कृते रूपं जातम् अति तास ति ति इत्यस्य स्थाने डा आदेशो भवति। लुटः प्रथमस्य डारौ रसः डा आदेशे डकारस्य इत्संज्ञा लोपो भवति। आ इति अवशिष्यते। डकारस्य इत्संज्ञा अस्ति अतः अयम् आदेशः प्रत्ययः डित् अस्ति। डित्वस्य फलं टेर् लोपः। यद्यपि पूर्वस्य भसंज्ञा तु अत्र नास्ति तथापि डित्व विधान सामर्थ्यात् भसंज्ञायाः अभावे अपि अतितास् इत्यत्र यह टिः वर्तते आस तस्य लोपो भवति। टिलोपे कृते रूपम् अवशिष्टम् अतित आ सम्मेलने अतीता। लुटि सर्वेषु प्रत्ययेषु परतः पूर्व रूपं भविष्यति। तासः इडागमे कृते अतीतास् इति तत्र प्रत्ययः योजनीयः। एक वचने टिपि तिपः स्थाने डादेशे डित्वा तिलोपे अतिता इति रूपम्। द्विवचने तसः स्थाने रौ आदेशः अस्ति। तस्मिन् परे रूपं जातम् अतितास् रौ सकारस्य लोपः रीच रादौ प्रत्यये परे सलोपो भवति। सकार लोपे कृते अतितारौ इति रूपम्। एवं बहुवचने झेः स्थाने रस आदेशो भवति। तस्मिन्नपि परे सकारस्य लोपो भवति। सकार लोपे कृते रूपं जातम् अतितारः। मध्यम पुरुषैक वचने सिपि अतितास् सी इत्यत्र सी इति सकारादि प्रत्ययः अस्ति। तस्मिन् परे तासः सकारस्य तासस्त्योर् लोपः इति सूत्रेण लोपो भवति। तासे सकारस्य लोपे कृते रूपं सिद्धम् अतितासि। अग्रे थसि थे मिपि वसि मसि एषु परेषु सकारस्य लोपो नास्ति। अतः अतितास् इत्यनेन सह प्रत्ययो योजनीयः रूपं सिद्धम्। मध्यम पुरुष द्विवचने अतितास्थः बहुवचने अतितास्थः। उत्तम पुरुषैक वचने अतितास्मि द्विवचने अतितास्वः बहुवचने अतितास्मः। एवं च लुटि रूपाणि सिद्धानि अतिता अतितारौ अतितारः अतितासि अतितास्थः अतितास्थः अतितास्मि अतितास्वः अतितास्मः। लिटि प्रथम पुरुषैक वचने तिवादेशे अतति शपं बाधित्वा स्यतासि लृलुटोः इति स्यः विकरणः स्यः प्रत्ययः तस्य बलाद्यार्धातुकत्वात् इडागमः अत इ स्य इ इति इणः परः यः स्यः प्रत्ययः तदवयवः यः सकारः तस्य आदेश प्रत्यययो इत्यनेन मूर्धन्यादेशः। अतिश्य इति रूपं जातम् तत्र प्रत्ययं योजयतु।
प्रथम पुरुषैक वचने अतिष्यति, द्विवचने अतिष्यतः, बहुवचने अतिष्य अन्ति, अतो गुणे पर रूपे अतिष्यन्ति। मध्यम पुरुषैक वचने अतिष्यसि, द्विवचने अतिष्यथः, बहुवचने अतिष्यथ। उत्तम पुरुषे त्रिषु वचनेषु मिपि वसि मसि च परे अतिष्य इति अंगस्य य अन्त्यः अकारः तस्य अतो दीर्घो यहि इति दीर्घः। दीर्घे कृते अतिष्यामि, अतिष्यावः, अतिष्यामः इति रूपाणि। एवं च दृष्टि रूपाणि सिद्धानि अतिष्यति, अतिष्यतः, अतिष्यन्ति, अतिष्यसि, अतिष्यथः, अतिष्यथ, अतिष्यामि, अतिष्यावः, अतिष्यामः। लोटी प्रथमम लड्वत् रूपाणि साध्यानि उक्तमेव भूधातु निरूपण प्रसंगे यथा लटी रूपाणि भवन्ति तथैव रूपाणि साध्यानि लोटी लकारे प्रथम पुरुषैक वचने तिवादेशे कर्तरि शप इति शपि अत ति अतति इति लड्वत् रूपं सिद्धं। तदनन्तरं लोटः विशेष प्रक्रिया भवति। एरुः इति ते इकारस्य स्थाने उकारः आदेशो भवति। तर्हि अततु इति रूपं जायते। तत्र तु शब्दस्य स्थाने तुह्योस्तातं आशिष्यन्यतरस्याम् इत्यनेन आशिषि अर्थे विकल्पेन तातंगादेशो भवति। तातंगादेशे कृते रूपं सिद्ध्यति अततात्, तातंगः अभावे अततु। द्विवचने तसः स्थाने लोटो लंगवत् इति लंगवद् भावेन तामादेशो भवति। तस्थस्थमिपां तान्तन् तामः इति सूत्रेण। तर्हि रूपं भवति अतताम्। बहुवचने लड्वत् अतन्ति इति साधयित्वा एरुः इति इकारस्य उकारः अतन्तु। मध्यम पुरुषैक वचने लड्वत् अतसि इति साधयित्वा सेह स्थाने सेर् ह्यपिच इत्यनेन हि आदेशो भवति। हि इत्यादेशे कृते रूपं जातम् अत हि। हेः स्थाने आशिषि अर्थे तुह्योस्तातंगाशिष्यन्यतरस्याम् इत्यनेन विकल्पेन तातंगादेशो भवति। तातंग पक्षे रूपं जातम् अततात्। तातंगः अभावे हि शब्दस्य अतो हे इति सूत्रेण लोपो भवति। लोपे कृते रूपं सिद्ध्यति अतः। एवं च मध्यम पुरुषैक वचने रूपद्वयम् अतः अततात्। मध्यम पुरुष द्विवचने थशः स्थाने तम आदेशः तस्थस्थमिपां तान्तन् तामः इत्यनेन तर्हि रूपं सिद्ध्यति अततम्। बहुवचने थस्य स्थाने त आदेशः अतत। उत्तम पुरुषे मिपः स्थाने मेर्निः इति सूत्रेण निः आदेशो भवति। किंच आडुत्तमस्य पिच्च इत्यनेन उत्तम पुरुषस्य त्रयाणाम् अपि प्रत्ययानाम् आडागमो भवति। टित्वात् सह आगम आदि भवति। अत आ नी सवर्ण दीर्घे अतानि। एवं द्विवचने अताव, बहुवचने अताम। नित्यंगितः इत्यनेन वसः मसः सकारस्य लोपो भवति। यं पूर्वोक्तैव सर्वा प्रक्रिया स्मार्यते। यतोहि बहूनां दिनानां मासानाम् अनन्तरं परस्मैपदिनः धातोः रूपाणि उच्यन्ते। तर्हि लोटी रूपाणि सिद्धानि अततु अततात्, अतताम् अतन्तु, अत अततात्, अततम् अतत, अतानि अताव अताम। लङि लटः अपेक्षया कः विशेषः? तो एकः आगमस्य लुङ् लङ् दृङ् छडुदात्तः इति प्राप्तम् अडागमं बाधित्वा आडजादीनाम् इति सूत्रेण
अजादित्वात् धातोः आडागमो भवति। अपरम इकारस्य इतश्च इति लोपो भवति। ते इकारस्य से इकारस्य मिपः स्थाने अमादेशो भवति। तस्थस्थमिपां तान्तं तामः तसः स्थाने ताम आदेशो भवति। अन्ते अपि इकारस्य लोपो भवति। तदनन्तरं संयोगान्त तकार लोपो भवति। थसः स्थाने तम आदेशो भवति। थस्य स्थाने त आदेशो भवति। बसः मसः सकारस्य नित्यंगितः इति लोपो भवति। तस्मिन् परे व प्रत्यय परे म प्रत्यय परे अदन्तस्य अंगस्य अतो दीर्घो ययि इति दीर्घो भवति। एवं च आडागमे कृते आटः आकारस्य धातोः अकारस्य च उभयोः स्थाने आटश्च इति वृद्धिः एकादेशः आकारो भवति। एवं च रूपाणि भवन्ति लङि आतत् आतताम् आतन् आतः आततम् आतत आतम् आताव आताम। विधिलिंगी विद्यादिषु अर्थेषु अत धातोः लिंगी लकारे लिंग स्थाने प्रथम पुरुषैक वचने तिवादेशे कर्तरि शप इति शपि अत ति यासुट् परस्मै पदेषु धातो निच्च इत्यनेन तिवादीनां प्रत्ययानां यासु डागमो भवति सह टित्वात् आदिः भवति। तर्हि रूपं जातम् अत यास्ति तकारस्य सुट्तिथोः इत्यनेन सुडागमो भवति। द्वयोः अपि सकारयोः यासुटः सकारस्य सुटः सकारस्य च लिंगः सलोपो नन्त्यस्य इत्यनेन लोपो भवति। रूपम् अवशिष्टम् अत या ति। या इत्यस्य स्थाने अतो ये यः इति सूत्रेण इ आदेशो भवति। इ आदेशे कृते अत इय शपः अकारस्य इय इकारस्य च द्वयोः स्थाने आद्गुणः इति गुणो भवति। गुणे कृते अतेय इति रूपं जातम्। यत्र यत्र अग्रे प्रत्यये परतः वल अस्ति तत्र तत्र यकारस्य लोपो व्योर्वलि इति लोपो भवति। यत्र वल परो नास्ति तत्र लोपो यकारस्य न भवति अपितु वर्ण सम्मेलनं भवति। यथा प्रथम पुरुषैक वचने तिपि ते इकारस्य इतश्च इति लोपे तकारः बल अस्ति तस्मिन् परे यह यकारस्य लोपो व्योर्वलि इति लोपे किं रूपं जातम् अतेत। द्विवचने तशः स्थाने तामादेशे अतेयताम् यकार लोपे अतेताम्। बहुवचने झेः स्थाने झेर्जुस् इति सूत्रेण जुसादेशे अतेय उस्। अत्र यकारात् परः वल् नास्ति उकारः अच अस्ति अतः अत्र यकार लोपो न भवति। यकारः श्रूयते अतेय उस् वर्ण सम्मेलने अतेयुस् ऋत्वे विसर्गे अतेयुः। मध्यम पुरुषैक वचने शिपि इकारस्य इतश्च इति लोपे अतेय स सकारः वल अस्ति तस्मिन् परे यकार लोपे अतेस् सकारस्य ऋत्वे विसर्गे अतेः। द्विवचने थसः तमि तकारः वल अस्ति तत्र यकार लोपो भवति अतेतम्। बहुवचने थस्य तादेशे तकारे परे यकार लोपे अतेत इति रूपम्। उत्तम पुरुषैक वचने मिपः स्थाने तस्थस्थमिपां तान्तं तामः इत्यनेन अमादेशे अतेय अम्। अत्र अकारः परः अस्ति अच बल परो नास्ति अतः यकार लोपो न भवति सम्मेलने अतेयम्। द्विवचने बहुवचने च वसि मसि परतः वकारः अपि वल मकारः अपि वल तस्मिन् परे यकार लोपो भवति।
वसः मसः सकारस्य नित्यङ्गितः इति लोपो भवति तर्हि रूपं भवति अतेव अतेम। एवं च लिंगि रूपाणि सन्ति अतेत् अतेताम् अतेयुः अतेः अतेतम् अतेत अतेयम् अतेव अतेम। आशीर्लिंगी लिंगः स्थाने तिवादिषु आदेशेषु कृतेषु अत्र ये तिवादयः सन्ति ते सार्वधातुक संज्ञकाः न सन्ति अपितु आर्धधातुक संज्ञकाः सन्ति। लिंगाशिषि आशिषि लिंगस्तिङ् आर्धधातुक संज्ञः स्यात् तिङाम् आर्धधातुकत्वात् अत्र शप विकरणो न भवति। अत धातोः आशीर्लिंगी लिंगस्थाने तिपि अत ति तिपः आर्धधातुकत्वात् शपः विकरणस्य अभावः तर्हि अत ति इत्यत्र यासुट् परस्मै पदेषु धातो ङिच इत्यनेन तिपः यासुडागमः अत यास ति तकारस्य शुट्तिथो इति शुडागमः अत यास स ति ते इकारस्य इतश्च इति लोपः अत यास स त सकारस्य पर्यायेण पूर्वं प्रथमस्य सकारस्य तदनन्तरं द्वितीयस्य सकारस्य संयोगादित्वात् स्को संयोगाद्यो रन्ते च इत्यनेन लोपः लोपे कृते रूपं सिद्ध्यति अत्यात्। द्विवचने तसः स्थाने तामादेशे तकारस्य सुडागमे या सुडागमे तकारस्य सुडागमे सकारद्वयम् अस्ति तत्र प्रथमस्य सकारस्य संयोगादित्वात् हलिपर्तः लोपो भवति द्वितीयस्य अत्र लोपो न भवति यतो हि हल् परः नास्ति सतः संयोगस्तु अस्ति तस्मात् परः संयोगात् परः आकारः अच वर्तते अतः अत्र सकारः छोटः सकारः श्रूयते। द्विवचने रूपं सिद्धम् अत्यास्ताम् बहुवचने अत्यासुः यास झेर स्थाने उसादेशा जुषादेशा झेर जुष जुषी उस अवशिष्यते अत यास उस सम्मेलने अत्यासुस ऋत्वे विसर्गे अत्याशुः। मध्यम पुरुषैक वचने सीपी अत यास सी से इकारस्य लोपः इतश्च इत्यनेन संयोगादेः सकारस्य स्को संयोगाद्यो इति लोपः तर्हि अत्यास इति रूपम् अवशिष्टं सकारस्य पदान्ते ऋत्वे विसर्गे अत्याः इति रूपम्। द्विवचने थशः स्थाने तमादेशे अत यास तम सम्मेलने अत्यास्तम अत्र यासुटः सकारस्य लोपः अस्ति तकारस्य यः सुडागमः तस्य लोपो नास्ति। एवमेव बहुवचने अत्यास्त इत्यत्रापि यासुटः सकारस्य लोपः अस्ति अत्यास्त। उत्तम पुरुषैक वचने मिपि मिपः स्थाने तस्थस्थमिपां तान्तं तामः इत्यनेन अमादेशः अत यास अम सम्मेलने अत्यासम्। द्विवचने बहुवचने वसि मसि च परे सकारस्य उभयोः लोपो भवति नित्यङ्गितः इत्यनेन सकार लोपे कृते अत यास्व अत यास्म सम्मेलने अत्यास्व अत्यास्म इति रूपम्। एवं च आशीर्लिंगी रूपाणि जातानि अत्यात् अत्यास्ताम् अत्यासुः अत्याः अत्यास्तम् अत्यास्त अत्यासम् अत्यास्व अत्यास्म। अग्रे लुङि लकारे अत्र प्रक्रियायां कश्चन विशेषः अस्ति तं विशेषं दर्शयति ग्रन्थकारः। लुङि आ तिस् ई त इति स्थिते अत धातोः
भूतकालिक क्रियावृत्ते लुंग इति सूत्रेण लुंग लकारः भवति। लुंगि लकारे परतः लुंग लंग लिंग छोटुदात्तः इत्यनेन प्राप्तम् अडागमं बाधित्वा आडागमो भवति। आडजादीनाम् आडागमे कृते आ अत आकारस्य अकारस्य च स्थाने आटश्च इति वृद्धिर्भवति। आत इति रूपं जातम्। लुङः स्थाने प्रथम पुरुषैक वचने तिवादेशे आत ति टिपः सार्वधातुक संज्ञा अस्ति। सार्वधातुकत्वात् कर्तरि शप इति शप प्राप्तः अस्ति। तम प्राप्तं शपं बाधित्वा लुङि लकारे चिलि लुङि इति सूत्रेण चिलिः प्रत्ययो भवति। चिलेः स्थाने चिलेः सिच् इति सिजादेशो भवति। सिचि अनुबंध लोपे सकारः अवशिष्यते। किम रूपं जातम् आत स ति तेः इकारस्य लोपो भवति। इतश्च आत स त सिच् आर्धातुक संज्ञकः अस्ति। आर्धातुकं शेषः इति सूत्रेण सिचि अवशिष्टः सकारः वल अस्ति। व्यपदेशिवद् भावेन अयं वलादिः संजातः। वलाद्यार्धातुकत्वात् सिचः इडागमो भवति। इडागमे कृते रूपं जातम् आत इस त तकारस्य अप्रिक्त संज्ञा अस्ति। अप्रिक्त एकाल प्रत्ययः एक अल रूपः प्रत्ययः अस्ति अप्रिक्त संज्ञकः। अतः तस्य ईडागमो भवति। अस्ति सिचो प्रिक्ते विद्यमानात् सिचः। अत्र सिच विद्यमानः अस्ति। तस्मात् परस्य अस्तेश्च परस्य अप्रिक्तस्य हलः किं भवति ईट आगमो भवति। सिच विद्यमानः अस्ति तस्मात् परः अप्रिक्तः तकारः वर्तते। तस्य तकारस्य ईट आगमो भवति। टित्वात् आदिर्भवति। किं रूपं जातम् आत इस ईत एतावत् पर्यन्तं साधयित्वा अग्रे उच्यते। लुङि आतिस् ईत इति स्थिते। आत इस ईत इति स्थितिः अस्ति। अस्यां स्थितौ किं कार्यं कर्तव्यम् उच्यते ईट ईति। अनेन सूत्रेण सकारस्य लोपो विधीयते। इट इति इति सूत्रस्य अर्थः अस्ति इटः परस्य सस्य लोपः स्यात् इति परे। पदद्वयम् अत्र वर्तते। इटः इति पंचम्येक वचनान्तम्। अतः तस्माद्युत्तरस्य इति परिभाषया अर्थो भवति इटः अव्यवहित परस्य। इति इत्यत्र सप्तमी वर्तते सप्तम्येक वचनान्तम्। अतः अर्थः अस्ति इति परे। प्रथमः यः इट् सः सिचः विहितः यः इडागमः आर्धातुकस्य वलादेः इत्यनेन तस्य बोधकः। द्वितीयः यः ईट् सः अस्ति सिचो प्रिक्ते इत्यनेन अप्रिक्तस्य विहितः ईट् आगमः। अत्र सस्य इति पदम् अनुवर्तनीयम् रात् सस्य इति सूत्रात्। किंच लोपः इति पदम् अपि अनुवर्त्यते संयोगान्तस्य लोपः इति सूत्रात्। अतः अर्थो भवति इटः परस्य सस्य लोपः। घटयतु प्रयोगे प्रयोगः अस्ति आतिस् ईत। तत्र इटः इकारात् सिचः आगमः यः इट् इकारः तकारात् परः। तस्मात् इकारात् परः यः सकारः सिज रूपः सकारः तस्य सकारस्य लोपः विधीयते अनेन सूत्रेण। कुत्र भवति लोपः ईटि परे। सकारात् परः ईट अस्ति तकारस्य अप्रिक्तस्य विहितः।
सिचः यः सकारः तस्य सकारात् तस्मात् सकारात् पूर्वः अस्ति इट् आर्धातुकस्य बलादेः इत्यनेन विहितः तस्मात् परः अस्ति ईट् अस्ति सिचो प्रिक्ते इत्यनेन विहितः उभयोः मध्ये वर्तते सकारः एतादृशस्य सकारस्य अनेन सूत्रेण लोपो विधीयते इतः परस्य सकारस्य ईटि परे लोपो भवति तहिदं सूत्रम् अत्र प्रयोगे घटते इतः परः सकारः अस्ति सकारात् परः ईट् वर्तते अतः सकारस्य अनेन सूत्रेण लोपो विधीयताम् लोपे कृते किं रूपम् अवशिष्टम् आति ईत इदानीम् इकारात् परः इकारः सञ्जातः तयोः स्थाने इकारस्य ईकारस्य च स्थाने सवर्ण दीर्घः एकादेशः कर्तव्यः तत्र शङ्क्येत यत् इट इति इति सूत्रेण कृतः यः सलोपः स सलोपः सवर्ण दीर्घ दृष्ट्या असिद्धः असिद्धत्वात् सवर्ण दीर्घ विधायकं सूत्रं तत्र शकारं स्थितं पश्यति सः सकारः व्यवधानं भवति द्वयोः मध्ये द्वयोः स्थानिनोः इकारस्य ईकारस्य च मध्ये सकारः व्यवधानं भवति दीर्घस्तु भवति अव्यवहिते सवर्णे अचि परतः अकः सवर्णे अचि अव्यवहिते परे सति दीर्घो भवति एकादेशः अत्र तु मध्ये सकारः व्यवधानं भविष्यति सलोपस्य असिद्धत्वात् ततः कथम् अत्र सवर्ण दीर्घः भवितुम् अर्हति इति शङ्क्येत कथञ्चित् तस्याः शङ्कायाः समाधानं कृतं स्वयं ग्रन्थकारेण वार्तिकम् उपस्थाप्य वार्तिकम् अस्ति सिजलोप एकादेशे सिद्धो वाच्यः एकादेशे कर्तव्ये सिजलोपः असिद्धो न भवति अपितु सिद्ध एव भवति सिजलोपस्य सिद्धत्वात् सकारः व्यवधानं न जायते अतः उभयोः इकारस्य च स्थाने सवर्ण दीर्घः एकादेशो भवति दीर्घे कृते रूपं भवति आतीत् एवं च लुङि रूपाणि भविष्यन्ति आतीत् आतिष्ठाम् आतिषुः आतीः आतिष्ठम् आतिष्ठ आतिशम् आतिष्व आतिष्म लृङि आतिष्यत् आतिष्यताम् आतिष्यन् आतिष्यः आतिष्यतम् आतिष्यत आतिष्यम् आतिष्याव आतिष्याम एवं च अस्य धातोः सर्वाणि रूपाणि उक्तानि इदानीं माङः प्रयोगे आडागमस्य अभावे वृद्धिं वृद्धेः प्राप्तिं दर्शयित्वा तस्य निषेधो वक्ष्यते एतत् सर्वम् अग्रिमे पाठे वयं पठिष्यामः अद्य पाठविरामः अत्रैव भवतु ओम शान्ति शान्ति शान्ति।